श्रीमद्भागवत महापुराणं तृतीयस्कन्धः अथ अष्टादशोऽध्यायः 18வது अध्यायं हिरण्याक्षन् वराहभगवानुडन् पोरिडल्। मैत्रेय उवाच तदेवमाकर्ण्य जलेशभाषितं महामनास्तद्विगणय्य दुर्मदः हरेर्विदित्वा गतिमङ्गनारदात् रसातलं निर्विविशेत्वरान्वितः ददर्श तत्राभिजितं धराधरं प्रोनीयमानावनिमग्रदंष्ट्रया मुष्णन्तमक्ष्णा स्वरुचोरुनश्रिया जहास चाहो वनगोचरो मृगः आहैनमेह्यज्ञमहिं विमुञ्चनो रसौकसां विश्वसृजेयमर्पिता न स्वस्ति यास्यसि अनयाममेक्षतः सुराधमासादितसूकराकृते त्वं नः सपत्नैः अभवाय किम्ब्रुतो यो मायया हन्त्यसुरान् परोक्षजेत् त्वां योगमायाबलमल्पपौरुषं संस्थाप्य मूढप्रमृजे सुहृच्छुचः त्वयि संस्थिते गतया शीर्ष्णशीर्षणी अस्मद्भुजच्युतया ये च तुभ्यं बलिं हरन्त्यऋषयो ये च देवाः स्वयं सर्वेण भविष्यन्त्यमूलाः स तुद्यमानो हृदुरुक्ततोमरैः दंष्ट्राग्रगां काम् उपलक्ष्य भीतां तोदं वृषन्निरगादम्बुमध्यात् प्राहाहतः सकरेणुर्यत्ते बह तं निःसरन्तं सलिलादनुद्रुतो हिरण्यकेशोद्विरदं यथा जशः करालदंष्ट्रोशनिनिस्वनोऽब्रवीत् गदह्रियां किं त्वसतां विगर्हितं स गामुतस्तात्सलिलस्य गोचरे पिन्यस्य तस्यामददात्स्वसत्वम् अभिष्टुतो विश्वसृजा प्रसूनैः आपूर्यमानो विबुधैः पश्यतोरेः परानुशक्तं तपनीयोपकल्पं महागतं काञ्चनचित्रदंशं मर्माण्यभीक्ष्णं प्रदुदन्तं दुरुक्तैः प्रचण्डमन्युः प्रहसंस्तम्भभाषे। श्रीभगवानुवाच सत्यं वयं भुवनगोचरा मृगा युष्मद्विदान् मृगये ग्रामसिंहान् न मृत्युपाशैः प्रतिमुक्तस्य वीरा विकत्तनं तव गृह्णन्त्यभद्र एते वयं न्यासहरारसौकसां गतह्रियो गतयात्रावितास्ते तिष्ठामहेथापि कथञ्चिदाजौ स्तेयं क्वयामो बलिनोत्पाद्य वैरं त्वं भद्रतानां किल यूतपाधिपो घटस्वनो स्वस्तय आश्वनूहः संस्थाप्य चास्मान् प्रमृजाश्रुस्वकानां यस्वां प्रतिज्ञां नातिबिभर्त्य सभ्यः। मैत्रेय उवाच सोऽधिक्षिप्तो भगवता प्रलब्धश्चरुषा भृशम् आजहारोल्बनं क्रोधं क्रीड्यमानो हिराडिव सृजन्नमर्षितश्वासान् मन्युप्रचलितेन्द्रियः आसाद्य तरसा दैत्यो गदयाभ्यहनद्धरिम् भगवांस्तु गदावेगं
विसृष्टं रिपुनोरसि अवञ्चयत्तिरश्चीनो योगारूढ इवान्तकं पुनर्गतां स्वमादाय भ्रामयन्तम् अभीक्ष्णशः अभ्यधावद्हरिक्रुद्धः संरम्भादष्टदच्छदं ततश्च गतया रातिं दक्षिणस्यां ब्रुवि प्रभुः आजज्ञे स तु तां सौम्य गदया कोविदोहनत् एवं गदाभ्यां कुर्वीभ्यां हर्यक्षो हरिरेव च जिगीषयासु संरप्तौ अन्योन्यम् अभिजग्नतुः तयोस्पृदोस्तिग्मगदाहताङ्गयोः शताश्रवग्रानविवृद्धमन्योः विचित्रमार्गांश्चरतोर्जिगीषया व्यभातिलायामिव सुष्मिनोर्मृदः दैत्यस्य यज्ञावयवस्य माया गृहीतवाराहतनोर्महात्मनः कौरव्यमह्यां द्विशतोर्विमर्दनं दिदृक्षुरागातृषिभिर्वृतस्वराट् आसन्नशौण्डीरमपेतसाध्वसं कृतप्रतीकारमहार्य विक्रमं विलक्ष्य दैत्यं भगवान् सहस्रनीर्जगातनारायणमादिसूकरम् ब्रह्मोवाच एष ते देवदेवानामङ्घ्रिमूलमुपेयुषां विप्राणां सौरभेयीनां भूतानामप्यनागसाम् आगस्कृद्भयकृद्दुष्कृतः अस्मद्रातवरोऽसुरः अन्वेषणप्रतिरतो लोकान् अटति कण्टकः मैनं मायाविनं दृप्तं निरङ्कुशमसत्तमम् आक्रीडबालवद्देव यताशीविषमुत्थितं न यावदेशवर्धेत स्वां वेलां प्राप्य दारुणः स्वां देवमायामास्थाय तावज्जह्यगमच्युत एषा घोरतमा सन्ध्यालो गच्छम्बट्करी प्रभो उपसर्पति सर्वात्मन् सुराणां जयमावह अधुनैषोऽभिजिन्नाम योगो मौहूर्तिको ह्यगात् शिवाय नस्त्वं सुहृदामाशु निस्तरदुस्तरम् दिष्ट्या त्वां विहितं मृत्युमयमासादितः स्वयं विक्रम्यैनं हृदे हत्वा लोकानादेहि शर्मणि इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां तृतीयस्कन्धे हिरण्याक्षवधये नाम अष्टादशोऽध्यायः। हरे नमः हरे नमः हरे नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द।